नमो वेङ्कटेशाय। श्रीवेङ्कटाचलाधीशम् श्रियाध्यासितवक्षसम् श्रितचेतनमन्दारम् श्रीनिवासमहं भजे। श्रीवेङ्कटाचलाधीशम् श्रियाध्यासितवक्षसम् श्रितचेतनमन्दारम् श्रीनिवासमहं भजे। मुनयः सूतसर्वार्धतत्त्वज्ञ सर्ववेदान्तपारग येन चाराधितस्यद्यः श्रीमद्वेङ्कटनायकः भवत्यभीष्टसर्वार्थप्रदः तद्ब्रूहि नो मुने इति पृष्टस्तदासूतो ध्यात्वा स्वात्मनि तत्क्षणात् उवाच मुनिशार्दूलान् श्रूयतामिति वै मुनिः श्रीसूतः अस्ति किञ्चिन्महद्गोप्यम् भगवत्प्रीतिकारकम् पुरा शेषेण कथितम् कपिलाय महात्मने नाम्नाम् 800 पुण्यम् पवित्रम् पापनाशनम् आदाय हेमपद्मानि स्वर्णदीसम्भवानि च ब्रह्मा तु पूर्वमभ्यर्च्य श्रीमद्वेङ्कटनायकम् अष्टोत्तरशतैर्दिव्यैर्नामभिर्मुनिपूजितैः स्वाभीष्टम् लब्धवान् ब्रह्मा सर्वलोकपितामहः भवद्भिरपि पद्मैश्च समर्चस्तैश्च नामभिः तेषां शेषनगाधीश मानसोल्लासकारिणाम् नाम्नाम् 800 वक्ष्ये वेङ्कटाद्रिनिवासिनः आयुरारोग्यदं पुंसाम् धनधान्यसुखप्रदम् ज्ञानप्रदम् विशेषेण महदैश्वर्यकारकम् अर्चयेन्नामभिर्दिव्यैः वेङ्कटेशपदाङ्कितैः नाम्नाम् 800 ऋषिर्ब्रह्मा प्रकीर्तितः चन्दो अनुष्टुप् तथा देवो वेङ्कटेश उदाहृतः नीलगोक्षीरसम्भूतो बीजमित्युच्यते बुधैः श्रीनिवासस्तथा शक्तिः हृदयम् वेङ्कटाधिपः विनियोगस्तथाभीष्टसिद्ध्यर्थे च निगद्यते। ॐ नमो वेङ्कटेशाय शेषाद्रिनिलयाय च ॐ नमो वेङ्कटेशाय शेषाद्रिनिलयाय च वृषदृग्गोचरायाथ विष्णवे सततं नमः।